यस्मादिदं जगदुदेति चतुर्मुखाद्यं यस्मिन्नवस्थितमशेषमशेषमूले यन्नोपयाति विलयं च समस्तमन्ते दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः। चक्रं सहस्रकरचारुकरारविन्दे गुरुवी गदाधरवरश्च विभाति यस्य पक्षीन्द्रपृष्ठपरिरोपितपादपद्मो दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः। येनोद्धृता वसुमती सलिले निमग्ना नग्ना च पाण्डववधूस्तहितादुकूलैः सम्मोचितो जलचरस्य मुखाद् गजेन्द्रो दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः। यस्यार्द्रदृष्टिवशतस्तु सुरा समृद्धिं कोपेक्षणेन दनुजा विलयं व्रजन्ति भीताश्चरन्ति च यतोऽर्कयमानिलाद्या दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः। गायन्ति सामकुशलायमजं मखेषु ध्यायन्ति धीरमतयो यतयो विविक्ते पश्यन्ति योगिपुरुषा पुरुषं शरीरे दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः। आकाररूपगुणयोगविवर्जितोऽपि भक्तानुकम्पननिमित्तगृहीतमूर्ति यः सर्वगोपीकृतशेषशरीरशय्यो दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः। यस्याङ्घ्रिपङ्कजमनिद्रमुनीन्द्रवृन्दैः आराध्यते भवदवानलदाहशान्त्यैः सर्वापराधमविचिन्त्य ममाखिलात्मा दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः। यन्नामकीर्तनपरश्वपचोऽपि नूनं हित्वाखिलं कलिमलं भुवनं पुनाति दग्ध्वा ममाघमखिलं करुणेक्षणेन दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः। दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः।